ओं शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। किं निधाय हृदविश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां शिशुहितां कुरुवे तर्कसङ्ग्रहदीपिकाम्। तर्हि एतावत्पर्यन्तं मनसः अणुपरिमाणम् एव अस्ति, न तु विभुपरिमाणम् इति उक्तम्। किमर्थं? यदि मनः अपि आत्मवद् विभुः स्यात्, तर्हि विभुः स्यात्, तर्हि किं भवति? सर्वदा आत्मनः संयोगो भवति, तेन च सर्वदा ज्ञानमेव स्यात् इति अस्ति। तर्हि कः क्लेशः इति चेत् तत्संयोगस्य नित्यत्वेन सुषुप्त्यभावप्रसङ्गात् इति उक्तम्। तर्हि एतस्य अवगमनात् प्राक् इतोपि किञ्चित् चिन्तनीयमस्ति। किमित्युक्तौ विभु नाम किम्? सर्वमूर्तद्रव्यसंयोगित्वं। सर्वमूर्तद्रव्यसंयोगित्वं भवतु। इदानीं मनः विभु न भवति चेत् तत् किं भवेत्? मूर्तं भवेत्। नाम द्रव्येषु भवन्ति चेत् द्रव्याणि मूर्तानि भवन्ति अथवा विभूनि। तर्हि यदि न विभु चेत् तर्हि तत् मूर्तं। तर्हि सर्वमूर्तद्रव्यसंयोगित्वं विभुत्वं चेत् तर्हि मनसः अपि मूर्तत्वात् मनस्संयोगः अपि आत्मनः अस्ति चेदेव आत्मविभुः भवति। तर्हि तत्र इदानीं पश्यन्तु, अन्त्यतो गत्वा किमस्ति? विभु नाम किं? सर्वत्र सर्वदा प्रसृतं तद्विभुः खलु। तर्हि मनः सर्वदा सर्वत्र आत्मा सर्वत्र सर्वदा प्रसृतमेव अस्ति, व्याप्तमेव अस्ति। कश्चित् प्रदेशः एवं नास्ति यत् आत्मा नास्ति इति वक्तुम्, अत एव तद्विभुः खलु, सः विभुः आत्मा। तर्हि इदानीं मनसः मूर्तत्वम् अङ्गीक्रियते अथवा विभुत्वं नाङ्गीक्रियते चेत्, अणुपरिमाणं मनसः अङ्गीक्रियते चेदपि सर्वदा आत्मनस्संयोगः अस्ति वा न वा? आकाशघटसंयोगः यदा अस्ति तद्वत् सर्वदा आत्मनस्संयोगः अस्ति एव। तर्हि मनसः अणुत्वं नाङ्गीक्रियते, विभुत्वं नाङ्गीक्रियते चेत्, अणुत्वम् अङ्गीक्रियते चेदपि सर्वदा आत्मनस्संयोगः अस्ति इति तु समानम्। तर्हि सर्वदा ज्ञानसामान्यं प्रति यत् असमवायिकारणं तत्तु अस्ति एव। तथा च मनसः अणुत्वाङ्गीकारे किं नूतनतया किं साधितं? पूर्वोक्त आपत्तिस्तु तथैव अस्ति खलु। न च विभुद्वय संयोगोऽस्तु इति चेत् तत्संयोगस्य नित्यत्वेन सुषुप्त्यभावप्रसङ्गः इत्युक्तं। तर्हि सुषुप्त्यभावप्रसङ्गः मनसः अणुत्व अङ्गीकारेऽपि अस्ति खलु। किं भवति सुषुप्तौ इत्युक्तौ? सुषुप्तिः नाम किं? ज्ञानसामान्या भावावस्था सुषुप्त्यवस्था। यस्याम् अवस्थायां न किञ्चित् ज्ञानं जायते सा अवस्था भवति सुषुप्त्यवस्था। तर्हि अस्माकम् अवस्थात्रयमस्ति, जागृदवस्था, स्वप्नावस्था एवं सुषुप्त्यवस्था। तर्हि जागृदवस्थायाम् ऐन्द्रियं ज्ञानम् उत्पद्यते। सर्वाणि इन्द्रियाणि कार्यरतानि भवन्ति, ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि च। अतः ज्ञानेन्द्रियाणां यत् कार्यं तद्भवति। इदानीं स्वप्नावस्थायां बाह्येन्द्रियाणि यद्यपि न कार्यं कुर्वन्ति तथापि आन्तरिन्द्रियं मनः कार्यं करोति। मानसिकमेव प्रत्यक्षम् अस्माकं स्वप्नावस्थायां भवति। तर्हि जागृतावस्थायां भवतु स्वप्नावस्थायां वा भवतु यत्किञ्चित् ज्ञानम् अवश्यं भवति, किन्तु सुषुप्त्यावस्थायां न किञ्चित् ज्ञानं जायते इति वक्तव्यम्। तर्हि ज्ञानसामान्यं कुतो न जायते इत्युक्तौ तत्र असमवायिकारणाभावः। यतः मनः अस्ति, आत्मा अस्ति, विषयः अस्ति, सर्वमपि अस्ति सुषुप्त्यावस्थायां, कुतः ज्ञानं न जायते इत्युक्तौ तत्र किञ्चित् कारणं नास्ति इत्यतः तत्र ज्ञानं न जायते इति निरूपणीयम्। तर्हि तत् कारणं किं नाम इत्युक्तौ तत्र किं वदन्ति इत्युक्तौ तत्र आत्मनस्संयोगः नास्ति इति वक्तुं न शक्यते, यतः आत्मनस्संयोगः सर्वदा अस्ति। अतः तत्र किं क्रियते इत्युक्तौ ज्ञानं कदा जायते, कदा आत्मनस्संयोगः ज्ञानसामान्यं प्रति असमवायिकारणं भवति इत्युक्तौ अस्माकं शरीरे बह्व्यः नाड्यः भवन्ति।
तत्र काचित् नाडी भवति पुरीतत् इति। पुरीतत् इति नाम्ना काचित् नाडी भवति। तस्यां नाड्यां यदा मनः प्रविशति तदा सुषुप्तिः इति उच्यते। तर्हि कदा तदापि आत्मनः अस्ति। यदा पुरीतन्नाड्यां मनः प्रविशति तदा अपि आत्मनः अस्ति, किन्तु आत्मनः कदा ज्ञानसामान्यं प्रति कारणं भवति, कार्यकारी भवति इत्युक्तौ पुरीतन्नाडि व्यतिरिक्तस्थले यदा मनः अस्ति तदा यदा मनसा सह आत्मनः संयोगः भवति तदा ज्ञानम् उत्पद्यते। अतः पुरीतद् व्यतिरिक्तदेशावच्छेदेन आत्मनः संयोगः ज्ञानसामान्यं प्रति कारणम् इति उच्यते। तदेच्यते पुरीतद् व्यतिरिक्तप्रदेशात्मनः संयोगस्य सर्वदा विद्यमानत्वात् सुषुप्त्यभाव प्रसंगात्। तत्संयोगस्य नाम विभुद्वय संयोगः यदा अस्ति तदा पुरीतद् व्यतिरिक्तप्रदेश आत्मनः संयोगस्य सर्वदा विद्यमानत्वात्। यतः विभुद्वय संयोगः नित्यः भवति, सर्वदा अस्ति इत्यतः सर्वदात्मनः संयोगस्य विद्यमानत्वात् तत्र सर्वदा ज्ञानं स्यात्। अतः अणुत्वे तु यदा मनः पुरीतति नाड्यां प्रविशति तदा सुषुप्तिः, यदा निस्सरति तदा ज्ञानोत्पत्तिः इति अणुत्वसिद्धिः। तर्हि ज्ञानस्य कादाचित्कत्वं किं? कदाचित् ज्ञानं भवति कदाचित् न भवति इति कादाचित्कत्वं ज्ञानस्य मनसः अणुत्व अंगीकारे एव भवति। यदा पुरीतत् व्यतिरिक्तस्थले आत्मनः संयोगः भवति तदा ज्ञानम् उत्पद्यते। यदा मनः पुरीतति प्रविशति, इदानीं मनः अणु चेत् पुरीतति प्रविशति, पुरीतत् नाडीतः बहिरागच्छति इति उपपादयितुं शक्नुमः। तर्हि अतः इदानीं यदा पुरीतति प्रविशति तदा सुषुप्तिः, यदा तत्र नास्ति तदा तु ज्ञानोत्पत्तिः इति ज्ञानस्य कादाचित्कत्वव्यवस्था मनसः अणुत्वाङ्गीकारे एव सम्भवति इति एतैः तत्र। अतः अणुत्वम् अवश्यं मनसः अङ्गीकर्तव्यम् इति। अनेन द्रव्यनिरूपणं जातं, तदुत्तरं गुणनिरूपणम्। चक्षुर्मात्रग्राह्यो गुणो रूपं, रूपं लक्षयति चक्षुरिति संख्यादावति व्याप्तिवारणाय मात्रपदम्। इदं ज्ञातमेव। चक्षुर्मात्रग्राह्यत्वं, चक्षुर्ग्राह्यत्वं नाम किं? चक्षुरिन्द्रियजन्यप्रत्यक्षविषयत्वं। चक्षुरिन्द्रियजन्यप्रत्यक्षविषयत्वे सति गुणत्वमात्रोक्तौ संख्यादौ अतिव्याप्तिः, अतः मात्रपदम्। रूपत्वे अतिव्याप्तिवारणाय गुणपदम्। गुणत्वम् इदनाङ्गीक्रियते येनेन्द्रियेण या व्यक्तिर्गृह्यते इत्यादि न्यायेन गुणत्वमपि चक्षुरिन्द्रियेणैव गृह्यते इत्यतः तत्र अतिव्याप्तिः। प्रभाभित्तिसंयोगे अतिव्याप्तिवारणाय चक्षुर्मात्रग्राह्य जातिमत्वम्। अत्र अधिकं नोक्तं, सर्वं यद्यद् अस्ति तत् जातिघटितलक्षणम् इत्यादिकं सर्वं न्यायबोधिन्यामेव उक्तम्। अतः चक्षुरिन्द्रियजन्यप्रत्यक्षविषयत्वे सति चक्षुर्भिन्नेन्द्रियजन्यप्रत्यक्षविषयत्वाभावत्वे सति गुणत्वम् इत्युक्तावपि प्रभाघटसंयोगे इति तत्र उक्तम्। अत्र प्रभाभित्तिसंयोगे इति उच्यते। अतः जातिघटितलक्षणं तत्र स्वीकर्तव्यम् इति एतावदेव। अत्र अधिकं न प्रतिपादयामि, यतः इदं सर्वं पूर्वम् उक्तम् इत्यतः। अनन्तरं रूपं विभजते तच्च शुक्लनीलपीतरक्तहरितकभिषचित्रभेदात् सप्तविधं नन्वव्याप्यवृत्तिनीलादिसमुदाय एव चित्ररूपमिति चेत् इदानीं चित्ररूपम् इति सप्तमं रूपम् अङ्गीकृतं व्यतिरिक्ततया। नाम चित्ररूपम् इति कुत्र भवति इत्युक्तौ यत्र पटस्थले, चित्रपटस्थले नाना रूपविशिष्टतन्तुभिः यदा एकः पटः उत्पन्नः, मल्टी कलर इत्युच्यते खलु। इदानीं प्रायः अस्माभिः बहुभिः चित्रपटानि एव ध्रियन्ते, चित्रपटाः एव ध्रियन्ते। तर्हि नाना रूपविशिष्टतन्तुभिः यदा एकः पटः उत्पद्यते तत्र तत्पटे विद्यमानं रूपं चित्ररूपम् इति। इदानीम् अत्र आदौ आशंका किमित्युक्तौ चित्ररूपमित्यतिरिक्तं किमपि नास्ति। सर्वेषां रूपाणां समुदायस्यैव चित्ररूपमिति संज्ञा खलु। तर्हि सर्वाणि रूपाणि तु अङ्गीकृतान्येव, शुक्लनीलादिरूपाणि। तेषां समुदायः यत्र तत्र चित्ररूपमिति खलु उच्यते। तत् किमर्थम् अतिरिक्तम् अङ्गीकर्तव्यम्? यतः अव्याप्यवृत्तिनीलादिसमुदायः एव भवतु। अव्याप्यवृत्तित्वं नाम किं स्मरन्ति वा?
अव्याप्यवृत्तित्वम् कः अस्ति अव्याप्यवृत्तिपदार्थः? संयोगी एतद्वृक्षत्वात् कपि संयोगी तत्र किमपि लक्षणम् उक्तमासीत् प्रतियोगित्वस्य सामानाधिकरण्योभय सम्बन्धेन अभाववत्वम् उक्तं वा? उक्तं स्यात्। यत्र प्रतियोगी अभावौ द्वयोऽपि विद्येते सः पदार्थः अव्याप्यवृत्तिः इति। अग्रावच्छेदेन कपि संयोगः मूलावच्छेदेन कपि संयोगाभावः। तर्हि इदानीम् अव्याप्यवृत्ति नीलादिसमुदायः एव चित्ररूपम्। तर्हि एकस्मिन् पटे कस्मिंश्चित् भागे एकं रूपम् अपरस्मिन् भागे अपरं रूपम्। अव्याप्यवृत्ति इत्युक्तौ यत्र यस्मिन् भागे नीलरूपम् अस्ति तत्र रक्तरूपं नास्ति, यत्र पटे यस्मिन् भागे रक्तरूपम् अस्ति तत्र नीलरूपं नास्ति। अतः यस्मिन् पटे अव्याप्यवृत्तीनि नीलादिरूपाणि भवन्ति तत्र चित्ररूपम् इति भवतु, समुदायः एव भवतु। अव्याप्यवृत्तीनां नानारूपाणां समुदायः एव चित्ररूपम्, अतिरिक्तम् इति किमपि मास्तु इति चेत् न रूपस्य व्याप्यवृत्तित्वनियमात्। रूपं कदापि अव्याप्यवृत्ति न भवति, व्याप्यैव भवति रूपं। व्याप्यवृत्ति व्याप्यवृत्ति नाम किं? यस्मिन् अधिकरणे यद् रूपमस्ति तस्मिन् अधिकरणे तदभावः न सम्भवति कदापि, तद् व्याप्यवृत्ति। तर्हि अतः अव्याप्यवृत्ति नीलादिरूपाणां समुदायः एव चित्ररूपम् इति न संगच्छते। तर्हि पुनराशंका, ननु चित्रपटे अवयवरूपस्यैव प्रतीतिरस्त्विति चेत् चित्रपटे किमस्ति? चित्रपटं नाम किमित्युक्तौ, पटः नाम कः इत्युक्तौ नानारूपविशिष्टतन्तुभिः यः पटः उत्पन्नः सः पटः खलु चित्रपटः। तर्हि अतिरिक्तं रूपं चित्ररूपे पटे किमपि नास्ति, तन्तुषु रूपम् अस्ति खलु। तन्तुषु तु व्याप्यवृत्तिरूपाणि एव भवन्ति। यस्मिन् तन्तौ रक्तरूपमस्ति तस्मिन् तन्तौ रक्तरूपमेव अस्ति, अन्यद् रूपं नास्ति। तथापि नानारूपविशिष्टतन्तुभिः यत्र पटः उत्पन्नः तस्मिन् पटे तन्तुषु विद्यमानानि नानारूपाण्येव खलु तत्र भान्ति इति वक्तुम् अङ्गीकर्तुं शक्यते खलु। यतः येन तन्तुना यः भागः उत्पन्नः तस्मिन् भागे पटे तत् तन्तुरूपमेव खलु तत्र ज्ञायते। रेड् थ्रेड् भवति चेत् रेड् कलर् एव खलु दृश्यते। अतः तत्र पटस्य रूपम् इति किमपि मास्तु। चित्रपटस्थले नाना तन्तुषु विद्यमानानि नानारूपाण्येव तत्रापि भासन्ते, अतिरिक्तं रूपमिति किमपि पटे किमपि नास्ति। ननु चित्रपटे अवयवरूपस्य, अवयवरूपः नाम किं? पटस्य अवयवः कः? तन्तुः। तर्हि तन्तुरूपस्यैव तत्र भानं भवतु, पटे किमपि अतिरिक्तं रूपं नास्ति, तन्तुषु विद्यमानमेव रूपं तत्र भाति इत्यङ्गीक्रियताम्। किमर्थं चित्ररूपमित्यतिरिक्तम् अङ्गीकर्तव्यम् इत्याशङ्का। इति चेन्न रूपरहितत्वेन पटस्य अप्रत्यक्षत्वप्रसङ्गात्। इदानीं चक्षुरिन्द्रियेण कस्यचित् द्रव्यस्य प्रत्यक्षं भवेत् चेत् तत्र किमपेक्षते? आदौ रूपमपेक्षते। कुतः वायुः न ज्ञायते चक्षुरिन्द्रियेण इत्युक्तौ वायौ रूपं नास्ति। तर्हि यस्य द्रव्यस्य प्रत्यक्षम् अपेक्षते चाक्षुषप्रत्यक्षं तस्मिन् द्रव्ये समवायसम्बन्धेन रूपमस्ति चेदेव, समवायसम्बन्धेन रूपमस्ति चेदेव तस्य द्रव्यस्य प्रत्यक्षं स्यात्। यदि परम्परासम्बन्धेन कथञ्चिदपि स्यादित्युच्यते तर्हि अहं किमपि रक्तरूपविशिष्टं किमपि द्रव्यम् अहम् आकाशे स्थापयामि, तत्र वायुर्वाति, तर्हि तत्सम्बन्धात् किं वायोः चक्षुरिन्द्रियेण ज्ञानं भवति वा? न भवति। अतः यस्य द्रव्यस्य चाक्षुषप्रत्यक्षं भवति तस्मिन् द्रव्ये समवायसम्बन्धेन रूपं भवेदिति नियमः। इदानीं किमुक्तं पूर्वं पूर्वक्षिणा? पटे रूपं नास्ति, तन्तुषु रूपमस्ति, तदेव भाति। तर्हि कस्य कुत्र समवायसम्बन्धेन रूपमस्ति? तन्तुषु। तर्हि तन्तोः प्रत्यक्षं भवति, न तु पटस्य। तर्हि पटे समवायसम्बन्धेन किमपि रूपं नास्ति। चित्रपटे
समवायसम्बन्धेन किमपि रूपं नास्ति इत्यागतं। तर्हि किमपि रूपं नास्ति चेत् तर्हि पटस्य निरूपत्वं नाम रूपरहितत्वात् वायुरिव चित्रपटोऽपि प्रत्यक्षं तस्य प्रत्यक्षं न स्यात्। रूपरहितत्वेन पटस्य अप्रत्यक्षत्वप्रसङ्गात् तस्य प्रत्यक्षमेव न स्यात्। न च रूपवत् समवेतत्वं प्रत्यक्षत्वप्रयोजकम्। तर्हि भवता किमुक्तं समवायसम्बन्धेन रूपं प्रत्यक्ष चक्षुरिन्द्रियजन्य प्रत्यक्ष प्रयोजकम् इति उक्तं। तद्वत् स्वसमवायि समवेतत्वं भवतु। रूपवत् समवेतत्वं नाम किं? स्वसमवायि समवेतत्वं। तर्हि समवायसम्बन्धेन रूपवत्वमिव स्वसमवायि समवेतत्वसम्बन्धेन रूपवत्वमपि चाक्षुषप्रत्यक्षत्वे प्रयोजकं भवतु। तर्हि किं भवति इदानीं? नानातन्तुषु विद्यमानानि नानारूपाणि स्वसमवायि समवेतत्वसम्बन्धेन पटे विद्यन्ते। अतः पटस्य प्रत्यक्षं भवति इत्यङ्गीकर्तुं शक्यते खलु इति आशंका। न च रूपवत् समवेतत्वं प्रत्यक्षत्वप्रयोजकं गौरवात्। किं गौरवम्? अन्यत्र सर्वत्र तु समवायसम्बन्धेन रूपवत्वं प्रत्यक्षत्वप्रयोजकम्। अत्र तु यत्र तु चित्ररूपस्य प्रत्यक्षं भवति तत्र तावत् स्वसमवायसमवेतत्वं प्रयोजकम् इति अङ्गीकर्तव्यं चेत् पुनः तत्र किं भवति? कारणतावच्छेदकगौरवं। नाम कारणद्वयम् अङ्गीकर्तव्यम् अथवा कारणतावच्छेदकसम्बन्धस्य गौरवम्। एतावत्पर्यन्तं कथमस्ति इत्युक्तौ चाक्षुषप्रत्यक्षं प्रति समवायसम्बन्धेन रूपवत्वं कारणम् इत्यागतम्। इदानीं रूपवत्व स्वसमवाय समवेतत्व अन्यतरसम्बन्धेन रूपवत्वं कारणम् इति वक्तव्यं भवति। चाक्षुषप्रत्यक्षं प्रति द्रव्यचाक्षुषप्रत्यक्षं प्रति स्वसमवाय समवेतत्व अन्यतरसम्बन्धेन नाम केनचित् एकेन सम्बन्धेन रूपवत्वं कारणम् इति कार्यकारणभावः वक्तव्यं स्यात्। तर्हि किं भवति? कारणतावच्छेदकसम्बन्धे गौरवम्। इदानीम् अन्यतरसम्बन्धः ग्राह्यः इति। अतः तस्मात् पटस्य प्रत्यक्षत्व अनुपपत्तिः नाम किं? यदि समवायसम्बन्धेन पटे चित्ररूपं नाङ्गीक्रियते तर्हि पटस्य प्रत्यक्षत्व अनुपपत्तिः, प्रत्यक्षत्वं नैव स्यात्। अतः प्रत्यक्षत्व अनुपपत्त्या चित्ररूपसिद्धिः। अतः पटस्य प्रत्यक्षत्वं न स्यादित्यतः तदुपपत्त्यर्थं पटे चित्ररूपम् अङ्गीक्रियते। रूपस्य आश्रयमाह पृथिवीति आश्रयं विभज्य दर्शयति तत्रेति। इदम् अत्र किमपि वक्तव्यं नास्ति। स्थापयामि।